नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। जून् मासस्य प्रथमदिनादारभ्य पश्चिमबङ्गाल् राज्ये सर्वकार बस् यानेषु स्त्रीणां निःशुल्कयात्रापद्धतिं प्रख्याप्य मुख्यमंत्री श्री सुवेन्दु अधिकारी महोदयः राज्ये ह्रस्व दीर्घदूर बस् यानेषु सर्वत्र स्त्रीणां निःशुल्कयात्रापद्धतिः निर्वाचन समये भाजपसङ्घः वाग्दानं कृतमासीत्। पद्धतिमनुसृत्य QR कोड् अभिभाव्य अभिज्ञापत्रकद्वारा यात्रां कर्तुं शक्यते। गुणभोक्तुः छायाचित्रं नाम च अभिज्ञापत्रके विद्यते। एतदर्थं स्त्रियः सर्वकारकेन्द्रेषु निवेदनानि दातव्याः इति सर्वकारः निर्देशं करोति च। तृश्शूर पालक्काड जिल्ले सम्बन्ध्य शोर्नूर् देशे भारतनद्याः पारं कृत्वा रेल् संघस्य तृतीयसेतोः निर्माणप्रवर्तनानि पुरोगच्छन्ति। अधुना 11 स्थानोः निर्माणः एव प्रचलति। नूतनसेतौ द्विरेखा रेल् रथ्या समभवताम्। एतद्वारा द्वयोरपि दिशयोः रेल् यानानां यात्रा सुकरा भविष्यति। बिहार राज्यात् कोटिशमूल्ययुक्तानि यन्त्रसज्जीकरणानि एतदर्थम् आगतानि सन्ति। रेल् संघस्य उन्नतकर्मकरसङ्घाः आगत्य कर्मपुरोगतिं निरीक्षन्ते। सेतोः पूर्तीकरणात् परं भारतनद्यां समान्तराणि 5 सेतवः भवेयुः। 50-400 कोटिरूप्यकाणि व्ययीकृत्य एव नूतनपद्धतिः अन्तर्भवति। वातावरणम् अनुकूलं चेत् अस्मिन् वर्षे एव सेतोः पूर्तीकरणं भविष्यति इति ज्ञायते। धन्यवादः।